वेद संहितायां दशमे कांडे षष्ठम सूक्तम प्रथम ओम अरातीयोर भ्रातृव्यस्य दुर्हार्दो द्विशतः शिरः अपि वृश्चाम्योजसा द्वितीय ओम वर्म मय्यमयम् मणि फालाज्जातः करिष्यति पूर्णो मन्थेन मागमत् रसेना सह वर्चसा ओम तृतीय ओम यत्वा शिक्वः परावधि तक्षा हस्तेन वास्या आपस्त्वा तस्माज्जीवला पुनन्तो शुचयः शुचिम् चतुर्थः ओम हिरण्यस्रगयम् मणि श्रद्धां यज्ञम् महो दधत् गृहे वसतु नोतिथिः अथ पञ्चमः ओम तस्मै घृतम् सुराम् मध्वन्न मन्नम् क्षदामहे सनः पितेव पुत्रेभ्यः श्रेयः श्रेयश्चिकित्सतु भूयो भूयः श्वः श्वो देवेभ्यो मणिरेत्य षष्ठः ओम यम बध्नात् बृहस्पतिर् मणिम् फालम् घृतश्च्युत मुग्रम् खदिरमोजसे तमग्निः प्रत्यमुञ्चत सो अस्मै दुह आज्यम् भूयो भूयः श्वः श्वस्तेन त्वम् द्विषतो जहि सप्तमः ओम यम बध्नात् बृहस्पतिर् मणिम् फालम् घृतश्च्युत मुग्रम् खदिरमोजसे तमिन्द्रः प्रत्यमुञ्चत ओजसे वीर्यायकम् सो अस्मै बलमिद्दुहे भूयो भूयः श्वः श्वस्तेन त्वम् द्विषतो जहि अष्टमः ओम यम बध्नात् बृहस्पतिर् मणिम् फालम् घृतश्च्युत मुग्रम् खदिरमोजसे तम् सोमः प्रत्यमुञ्चत महेश्रोत्राय चक्षसे सो अस्मै वर्च इद्दुहे भूयो भूयः श्वः श्वस्तेन त्वम् द्विषतो जहि नवमः ओम यम बध्नात् बृहस्पतिर् मणिम् फालम् घृतश्च्युत मुग्रम् खदिरमोजसे तम् सूर्यः प्रत्यमुञ्चत तेनेमा अजयद्दिशः सो अस्मै भूतिमिद्दुहे भूयो भूयः श्वः श्वस्तेन त्वम् द्विषतो जहि दशमः ओम यम बध्नात् बृहस्पतिर् मणिम् फालम् घृतश्च्युत मुग्रम् खदिरमोजसे तम् बिभ्रच्चन्द्रमा मणि मसुराणाम् पुरोजयद् दानवानाम् हिरण्ययीः सो अस्मै श्रियमुद्दुहे भूयो भूयः श्वश्वस्तेन त्वम् द्विषतो जहि एकादशः ओम् यम बध्नात् बृहस्पतिर् वाताय मणिमाशवे सो अस्मै वाजिनम् दुहे भूयो भूयः श्वश्वस्तेन त्वम् द्विषतो जहि द्वादशः बारहवा ओम यम बध्नात् बृहस्पतिर् वाताय मणिमाशवे तेने माम् मणिना कृषि मश्विनावभिरक्षतः स भिषग्भ्याम् महो दुहे भूयो भूयः श्वः श्वस्तेन त्वम् द्विषतो जहि त्रयोदशः ओम यम बध्नात् बृहस्पतिर् वाताय मणिमाशवे तम् बिभ्रत् सविता मणिम् तेनेदमजयत्स्वः सो अस्मै सुण्डिताम् दुहे भूयो भूयः श्वः श्वस्तेन त्वम् द्विषतो जहि चतुर्दशः चौदवा ओम यम बध्नात् बृहस्पतिर् वाताय मणिमाशवे तमापो बिभ्रतिर्मणिम् सदा धावन्त्यक्षिताः स आभ्यो मृतमिद्दुहे भूयो भूयः श्वः श्वस् तेन त्वम् द्विषतो जहि पञ्चदशः पन्द्रहवा ओम यम बध्नात् बृहस्पतिर् वाताय मणिमाशवे तम् राजा वरुणो मणिम् प्रत्यमुञ्चत शम्भुवम् सो अस्मै सत्यमिद्दुहे भूयो भूयः श्वः श्वस्तेन त्वम् द्विषतो जहि षोडशः ओम यम बध्नात् बृहस्पतिर् वाताय मणिमाशवे तम् देवा बिभ्रतो मणिम् स
सर्वान् लोकान् युधाजयन् स एभ्यो जितिमिद्दुहे भूयो भूयः श्वः श्वस्तेन त्वम् द्विषतो जहि। सप्तदशः ओम् यम बध्नाद् बृहस्पतिर् वाताय मणिमाशवे तमिमम् देवतामणिम् प्रत्यमुञ्चन्त शम्भुवम्। स आभ्यो विश्वमिद्दुहे भूयो भूयः श्वः श्वस्तेन त्वम् द्विषतो जहि। अष्टादशः अठारवां ओम् दितवस्तम बध्नतार्तवास्तम बध्नत संवत्सरस्तम् बध्वा सर्वम् भूतम् विरक्षति। एकोनविंशः उन्नीसवां ओम् अन्तर्देशा अबध्नत प्रदिशस्तम बध्नत प्रजापति सृष्टो मणिर् द्विषतो मेधरा अकः। विंशः बीसवां ओम् अथर्वाणो अबध्नता थर्वणा अबध्नत तैर्मेदिनो अंगिरसो दस्यूनाम् विभिदु पुरस्तेन त्वम् द्विषतो जहि। एकविंशः इक्कीसवां ओम् तम् धाता प्रत्यमुञ्चत स भूतम् व्यकल्पयत् तेन त्वम् द्विषतो जहि। द्वाविंशः बाईसवां ओम् यम बध्नाद् बृहस्पतिर् देवेभ्यो असुरक्षितिम् स मायम् मणिरागमद् रसेन सह वर्चसा। त्रयोविंशः ओम् यम बध्नाद् बृहस्पतिर् देवेभ्यो असुरक्षितिम् स मायम् मणिरागमत् सह गोभीरजाभिरन्नेन प्रजया सह। चतुर्विंशः चौबीसवां ओम् यम बध्नाद् बृहस्पतिर् देवेभ्यो असुरक्षितिम् स मायम् मणिरागमत् सह व्रीहियवाभ्याम् महसा भूत्या सह। पञ्चविंशः ओम् यम बध्नाद् बृहस्पतिर् देवेभ्यो असुरक्षितिम् स मायम् मणिरागमन् मधोर्घृतस्य धारया कीलालेन मणिः सह। षड्विंशः छब्बीसवां ओम् यम बध्नाद् बृहस्पतिर् देवेभ्यो असुरक्षितिम् स मायम् मणिरागमद् दूर्जया पयसा सह द्रविणेन श्रिया सह। सप्तविंशः सत्ताईसवां ओम् यम बध्नाद् बृहस्पतिर् देवेभ्यो असुरक्षितिम् स मायम् मणिरागमत् तेजसा त्विष्या सह यशसा कीर्त्या सह। अष्टाविंशः ओम् यम बध्नाद् बृहस्पतिर् देवेभ्यो असुरक्षितिम् स मायम् मणिरागमत् सर्वाभिर्भूतिभिः सह। एकोनत्रिंशः उन्तीसवां ओम् तमिमम् देवतामणिम् मह्यम् ददतु पुष्टये अभिभुम् क्षत्रवर्धनम् सपत्नदम्भनम् मणिम्। त्रिंशः तीसवां ओम् ब्रह्मणा तेजसा सह प्रतिमुञ्चामि मे शिवम् असपत्नः सपत्नः सपत्नान् मे धरा अकः। एकत्रिंशः इगतीस्मा ओम् उत्तरम् द्विषतो मामयम् मणिः कृणोतु देवजाः यस्य लोका इमे त्रयः पयो दुग्धमुपासते। समायमधिरोहतु मणिश्रैष्ठ्याय मूर्धतः। द्वात्रिंशः बत्तीस्मा ओम् यम् देवाः पितरो मनुष्या उपजीवन्ति सर्वदा समायमधिरोहतु मणिश्रैष्ठ्याय मूर्धतः। त्रयस्त्रिंशः ओम् यथा बीजमुर्वरायाम् कृष्टे फालेन रोहति एवा मयि प्रजापशवोन्नमन्नम् विरोहतु। चतुस्त्रिंशः ओम् यस्मै त्वा यज्ञवर्धन मणे प्रत्यमुचम् शिवम् तन्त्वम् शतदक्षिणा मणे श्रैष्ठ्याय जिन्वतात्। पञ्चत्रिंशः ओम् एतमिद्मम् समाहितम् जुषाणो अग्ने प्रतिहर्यसो होमैः तस्मिन् विदेम सुमतिम् स्वस्ति प्रजाम् चक्षुः पशून् समिद्धे जातवेदसि ब्रह्मणा। अथ अथर्वेद संहितायाम्।
दशमे कांडे सप्तमं सूक्तम्। ओम प्रथमा ओम कस्मिन्नंगे तपो अस्याधितिष्ठति कस्मिन्नंगादितमस्याध्याहितम् क्व व्रतम् क्व श्रद्धास्य तिष्ठति कस्मिन्नंगे सत्यमस्य प्रतिष्ठितम्। द्वितीय ओम कस्मादंगाद्दीप्यते अग्निरस्य कस्मादंगात् पवते मातरिष्वा कस्मादंगाद्विमिमीते धिचंद्रमा महस्कंभस्य मिमानो अंगम्। तृतीय ओम कस्मिन्नंगे तिष्ठति भूमिरस्य कस्मिन्नंगे तिष्ठत्यंतरिक्षम् कस्मिन्नंगे तिष्ठत्याहिताद्यौ कस्मिन्नंगे तिष्ठत्युत्तरम् दिवः। चतुर्थ ओम क्व प्रेप्सन् दीप्यत ऊर्ध्वो अग्निः क्व प्रेप्सन् पवते मातरिष्वा यत्र प्रेप्सन्ति रभियन्त्यावृतः स्कम्भम् तम् ब्रूहि कतमस्वि देवसः। पञ्चम ओम् क्वार्धमासा क्वयन्ति मासा संवत्सरेण सह संविदानाः यत्र यन्त्रितवो यत्रार्तवः स्कम्भम् तम् ब्रूहि कतमस्वि देवसः। ओम् क्व प्रेप्सन्ति युवती विरूपे अहोरात्रे द्रवतः संविदाने यत्र प्रेप्सन्तीरभियन्त्यापः स्कम्भम् तम् ब्रूहि कतमस्वि देवसः। ओम् सप्तमः ओम् यस्मिन् स्तब्ध्वा प्रजापतिर्लोकान् सर्वा अधारयत् स्कम्भम् तम् ब्रूहि कतमस्वि देवसः। अष्टमः ओम् यत्परममवमम् यच्च मध्यमम् प्रजापतिः ससृजे विश्वरूपम् कियता स्कन्धः प्रविवेश तत्र यन्न प्राविशत् कियत् तद्बभूव। नवमः ओम् कियता स्कम्भः प्रविवेश भूतम् कियद् भविष्यदन्वाशयेस्य एकम् यदङ्गमकृणोत् सहस्रधा कियता स्कम्भः प्रविवेश तत्र। दशमः ओम् यत्र लोकांश्च कोशांश्चापो ब्रह्म जना विदुः असच्च यत्र सच्चान्त स्कम्भम् तम् ब्रूहि कतमस्वि देवसः। एकादशः ग्यारहवा ओम् यत्र तपः पराक्रम्य व्रतम् धारयत्युत्तरम् ऋतम् च यत्र श्रद्धा चापो ब्रह्म समाहिताः स्कम्भम् तम् ब्रूहि कतमस्वि देवसः। द्वादशः ओम् यस्मिन् भूमिरन्तरिक्षम् द्यौर्यस्मिन्नध्याहिता यत्राग्निश्चन्द्रमा सूर्यो वातस्तिष्ठन्त्यार्पिताः स्कम्भम् तम् ब्रूहि कतमस्वि देवसः। त्रयोदशः तेरहवा ओम् यस्य त्रयस्त्रिंशद्देवा अङ्गे सर्वे समाहिताः स्कम्भम् तम् ब्रूहि कतमस्वि देवसः। चतुर्दशः चौदहवा ओम् यत्र ऋषयः प्रथमजा ऋचःसाम यजुर्मही एकर्षिर्यस्मिन्नार्पितः स्कम्भम् तम् ब्रूहि कतमस्वि देवसः। पञ्चदशः पन्द्रमा ओम् यत्रामृतम् च मृत्युश्च पुरुषेधिः समाहिते समुद्रो यस्य नाड्यः पुरुषेधिः समाहिताः स्कम्भम् तम् ब्रूहि कतमस्वि देवसः। षोडशः ओम् यस्य चतस्रः प्रदिशो नाड्यस्तिष्ठन्ति प्रथमाः यज्ञो यत्र पराक्रान्तः स्कम्भम् तम् ब्रूहि कतमस्वि देवसः। सप्तदशः ओम् ये पुरुषे ब्रह्म विदुस्ते विदुः परमेष्ठिनम् यो वेद परमेष्ठिनम् यश्च वेद प्रजापतिम् ज्येष्ठम् ये ब्राह्मणम् विदुस्ते स्कम्भमनुसं विदुः। अष्टादशः ओम् यस्य शिरो वैश्वानरः चक्षुरङ्गिरसो भवन् अङ्गानि यस्य यातवः स्कम्भम् तम् ब्रूहि कतमस्वि देवसः। एकोनविंशः उन्नीसवा ओम् यस्य ब्रह्ममुखमाहुर्जिह्वाम् मधुकषामुत विराजमूधो यस्याहु स्कम्भम् तम् ब्रूहि कतमस्वि देवसः। विंशः बीसवा ओम् यस्माद्रिचो अपातक्षन्
यजुर्यस्मादपाकषन् सामानीयस्य लोमान्यथर्वाङ्गिरसो मुखम् स्कम्भम् तम् ब्रूहि कतमस्वि देवसः। एकविंशः 21वां ओम् असच्छाखाम् प्रतिष्ठन्तीम् परमामिव जना विदुः उतो सन्मन्यन्ते वरे ये ते शाखामुपासते। द्वाविंशः 22वां ओम् यत्रादित्याश्च रुद्राश्च वसवश्च समाहिताः भूतञ्च यत्र भव्यञ्च सर्वे लोकाः प्रतिष्ठिताः स्कम्भम् तम् ब्रूहि कतमस्वि देवसः। त्रयोविंशः ओम् यस्य त्रयस्त्रिंशद्देवा निधिम् रक्षन्ति सर्वदा निधिम् तमद्य को वेद यम् देवा अभिरक्षथ। चतुर्विंशः 24वां ओम् यत्र देवा ब्रह्मविदो ब्रह्मज्येष्ठमुपासते यो वैनाम् विद्यात् प्रत्यक्षम् स ब्रह्मा वेदिता स्यात्। पञ्चविंशः 25वां ओम् बृहन्तो नाम ते देवा ये सतः परिजज्ञिरे एकम् तदङ्गम् स्कम्भस्यासदाहु परो जनाः। षड्विंशः 26वां ओम् यत्र स्कम्भ प्रजनयन् पुराणम् व्यवर्तयत् एकम् तदङ्गम् स्कम्भस्य पुराणामनुसंविदुः। सप्तविंशः 27वां ओम् यस्य त्रयस्त्रिंशद्देवा अङ्गे गात्रा विभेदिरे तान् वै त्रयस्त्रिंशद्देवा नेके ब्रह्मविदो विदुः। अष्टाविंशः 28वां ओम् हिरण्यगर्भम् परम मनत्युद्यम् जना विदुः स्कम्भस्तदग्रे प्रासिञ्चद्धिरण्यम् लोके अन्तरा। एकोनत्रिंशः ओम् स्कम्भे लोकाः स्कम्भे तपः स्कम्भे धृतमाहितम् स्कम्भम् त्वा वेद प्रत्यक्ष मिन्द्रे सर्वम् समाहितम्। त्रिंशः 30वां ओम् इन्द्रे लोका इन्द्रे तप इन्द्रे धृतमाहितम् इन्द्रम् त्वा वेद प्रत्यक्षम् स्कम्भे सर्वम् प्रतिष्ठितम्। एकत्रिंशः 31वां ओम् नाम नाम्ना जोहवीति पुरा सूर्यात् पुरोषसः यदजः प्रथमम् सम्बभूव सः तत्स्वराज्यमियाय यस्मान्नान्यत् परमस्ति भूतम्। द्वात्रिंशः 32वां ओम् यस्य भूमिः प्रमान्तरिक्षमुतोदरम् दिवम् यश्चक्रे मूर्धानम् तस्मै ज्येष्ठाय ब्रह्मणे नमः। त्रयस्त्रिंशः 33वां ओम् यस्य सूर्यश्चक्षुश्चन्द्रमाश्च पुनर्नवः अग्निम् यश्चक्र आस्यम् तस्मै ज्येष्ठाय ब्रह्मणे नमः। चतुस्त्रिंशः 34वां ओम् यस्य वातः प्राणापानौ चक्षुरङ्गिरसो भवन् दिशो यश्चक्रे प्रज्ञानी तस्मै ज्येष्ठाय ब्रह्मणे नमः। पञ्चत्रिंशः ओम् स्कम्भो दाधार द्यावा पृथिवी उभे इमे स्कम्भो दाधारोर्वन्तरिक्षम् स्कम्भो दाधार प्रदिशः षडुर्वीः स्कम्भ इदम् विश्वम् भुवनमाविवेश। षट्त्रिंशः 36वां ओम् यश्रमात् तपसो जातो लोकान् सर्वान् समानशे सोमम् यश्चक्रे केवलम् तस्मै ज्येष्ठाय ब्रह्मणे नमः। सप्तत्रिंशः 37वां ओम् कथम् वातो नेलयति कथम् न रमते मनः किमापः सत्यम् प्रेप्सन्तिर्नेलयन्ति कदाचन। अष्टात्रिंशः 38वां ओम् महद् यक्षम् भुवनस्य मध्ये तपसि क्रान्तम् सलिलस्य पृष्ठे तस्मिन् श्रयन्ते यौके च देवा वृक्षस्य स्कन्धः परित इव शाखाः। एकोनचत्वारिंशः ओम् यस्मै हस्ताभ्याम् पादाभ्याम् वाचा श्रोत्रेण चक्षुषा यस्मै देवाः सदा बलिम् प्रयच्छन्ति विमिते मितम् स्कम्भम् तम् ब्रूहि कतमस्वि देवसः। चत्वारिंशः 40वां
ओम अपतस्य हतम तमो व्यावृत्तः स पापमना सर्वाणि तस्मिन् ज्योतींषी यानि त्रीणि प्रजापतौ। एकचत्वारिंशः 41वां ओम यो वेतसं हिरण्ययम् तिष्ठन्तं सलिले वेद स वै गुह्यः प्रजापतिः। द्विचत्वारिंशः ओम तंत्रमेके युवती विरूपे अभ्याक्रामं वयतः षण्मयूखं प्राण्यातन्तु स्थिरते धत्ते अन्या नापवृञ्जाते न गमातो अन्तम्। त्रिचत्वारिंशः ओम तयोरहं परिनित्यंचो रिवन विजानामि यतरा पुरस्तात् पुमाननेनद् वयत्युद्गृणत्ति पुमानेनद् विजभाराधिनाके। चतुश्चत्वारिंशः 44वां ओम इमे मयूखा उपतस्तभुर् दिवं सामानि चक्रोस्तसराणि वातवे। अथ श्रीमद् अथर्वेद संहितायां दशमे कांडे अष्टमं सूक्तम्। प्रथमः ओम यो भूतं च भव्यं च सर्वं यश्चाधितिष्ठति स्वर्यस्य च केवलं तस्मै ज्येष्ठाय ब्रह्मणे नमः। ओम द्वितीयः ओम स्कंभे नेमे विष्टभिते द्यौश्च भूमिश्च तिष्ठतः स्कंभ इदं सर्वमात्मन्वद् यत् प्राणं निमिषच्च यत्। तृतीयः ओम तिस्रोह प्रजा अत्यायमायन् जन्या अर्कमभितो विशन्त बृहन्हतस्थौ रजसो विमानो हरितो हरिणीराविवेश। चतुर्थः ओम द्वादश प्रधयश्चक्रमेकं त्रीणि नभ्यानि कौतच्चिकेत तत्राहता त्रीणि शतानि शंकवः षष्टिश्च खीला अविचाचलाये। पंचम ओम इदं सवितर्विजानीहि षड्यमा एक एकजः तस्मिन् हापित्वमिच्छन्ते य एषाम् एक एकजः। षष्ठः ओम आविस्सन्निहितं गुहा जनन्नाम महत्पदं तत्रेदं सर्वमार्पित मेजत् प्राणत् प्रतिष्ठितम्। सप्तमः ओम एकचक्रं वर्तत एकनेमी सहस्राक्षरं प्रपुरो निपश्चा अर्धेन विश्वं भुवनं जजान यदस्यार्धं क्व तद्बभूव। अष्टमः ओम पञ्चबाही वहत्यग्रमेषां प्रष्टयो युक्ता अनुसंवहन्ति अयातमस्य ददृशेन यातं परं नेदीयो वरं दवीयः। नवमः ओम तिर्यग् विलश्चमस ऊर्ध्वबुध्नस्तस्मिन् यशो निहितं विश्वरूपं तदासत ऋषयः सप्तसाकं ये अस्य गोपा महतो बभूवुः। दशमः ओम या पुरस्ताद् युज्यते या च पश्चाद् या विश्वतो युज्यते या च सर्वतः यया यज्ञः प्रान्तायते तान्त्वा पृच्छामि कतमासर्चाम्। एकादशः 11वां ओम यदेजति पतति यच्च तिष्ठति प्राणदप्राणं निविशच्च यद्भुवत् तद्दाधार पृथिवीं विश्वरूपं तत्सम्भूय भवत्येकमेव। द्वादशः 12वां ओम अनंतं विततं पुरुत्रानंतमंतवच्चासमन्ते तेनाकपालश्चरति विचिन्वन् विद्वान् भूत मुतभव्यमस्य। त्रयोदशः ओम प्रजापतिश्चरति गर्भे अंतरदृश्यमानो बहुधा विजायते अर्धेन विश्वं भुवनं जजान यदस्यार्धं कतमस्य केतुः। चतुर्दशः ओम ऊर्ध्वं भरन्तमुदकं कुम्भेनेवोदहार्यं पश्यन्ति सर्वे चक्षुषा न सर्वे मनसा विदुः। पञ्चदशः 15वां ओम दूरे पूर्णेन वसति दूर ऊनेन हीयते महद्यक्षं भुवनस्य मध्ये तस्मै बलिं राष्ट्रभितो भरन्ति। षोडशः 16वां ओम यतः सूर्य उदेत्यस्तं यत्र च गच्छति तदेव मन्येहं ज्येष्ठं तदुनात्येति किञ्चन।
सप्तदश ओम ये अर्वांग मध्य उतवा पुराणम वेदम विद्वांसम अभितो वदंती आदित्यम एवते परिवदंती सर्वे अग्निम द्वितीयम त्रिवृतं च हंसम। अष्टादश अठारहवां ओम सहस्राण्यम वियतावस्य पक्षौ हरेर्हंसस्य पतत स्वर्गम सदेवान् सर्वान् नुरस्युपदद्य संपश्यन् याति भुवनानि विश्वा। एकोनविंशः उन्नीसवां ओम सत्येनोर्ध्वस्तपति ब्रह्मणार्वांग विपश्यति प्राणेन तिर्यं प्राणति यस्मिन् ज्येष्ठमधिश्रितम्। विंशः बीसवां ओम यो वैते विद्याधरणी याभ्याम निर्मथ्यते वसु स विद्वाय ज्येष्ठम मन्येत स विद्याद् ब्राह्मणम् महत्। एकविंशः इक्कीसवां ओम अपादग्रे समभवत् सो अग्रेस्वरा भरत चतुष्पाद भूत्वा भोग्यः सर्वमादत्त भोजनम्। द्वाविंशः बाईसवां ओम भोग्यो भवदथो अन्नमदद् बहु यो देवमुत्तरावन्त मुपासातै सनातनम्। त्रयोविंशः ओम सनातनमेनमाहु रुताद्य स्यात् पुनर्नवः अहो रात्रे प्रजायेते अन्यो अन्यस्य रूपयोः। चतुर्विंशः चौबीसवां ओम शतम सहस्रमयुतम न्यर्बुदम असंख्येयम् स्वमस्मिन् निविष्टम् तदस्य घ्नन्त्यभिपश्यत एव तस्माद् देवो रोचत एष एतत्। पञ्चविंशः पच्चीसवां ओम बालादेकमणीयस्क मुतैकम् नेव दृश्यते ततः परिष्वजीयसि देवता सा मम प्रिया। षड्विंशः ओम इयम् कल्याण्यजरा मर्त्यस्यामृता गृहे यस्मै कृताशये सयश चकार जजारसः। सप्तविंशः सत्ताईसवां ओम त्वं स्त्री त्वं पुमानसि त्वं कुमार उत्वा कुमारी त्वं जीर्णो दंडे न वैचसि त्वं जातो भवसि विश्वतो मुखः। अष्टाविंशः अट्ठाईसवां ओम उतैषां पितो तवा पुत्र एषां उतैषां ज्येष्ठः उत्वा कनिष्ठः एको ह देवो मनसि प्रविष्टः प्रथमो जातः सौ गर्भे अन्तः। एकोनचत्रिंशः उन्तीसवां ओम पूर्णात् पूर्णमुदचति पूर्णम् पूर्णेन सिच्यते उतो तदद्य विद्याम यतस्तत् परिषिच्यते। त्रिंशः तीसवां ओम एषा सनत्नी सनमेव जातैषा पुराणी परिसर्वं बभूव मही देव्युषसो विभाति सैके नैके नामिषता विचष्टे। एकत्रिंशः इकतीसवां ओम अविर्वै नाम देवतर्ते नास्ते परिवृता तस्या रूपेणे मे वृक्षा हरिता हरितस्रजः। द्वात्रिंशः ओम अन्ति संतम न जहात्यन्ति संतम न पश्यति देवस्य पश्य काव्यम् न ममार न जीर्यति। त्रयस्त्रिंशः तैतीसवां ओम अपूर्वे नेषिता वाचस्ता वदन्ति यथा यथम् वदन्तिर्यत्र गच्छन्ति तदाहुर्ब्राह्मणम् महत्। चतुस्त्रिंशः ओम यत्र देवाश्च मनुष्याश्चारा नाभाविवश्रिताः अपां त्वा पुष्पम् पृच्छामि यत्र तन्मायया हितम्। पञ्चत्रिंशः पैंतीसवां ओम येभिर्वात इषितः प्रवाति ये ददन्ते पञ्च दिशस्तधृचीः य आहुति मत्यमन्यन्त देवा अपाम नेतारः कतमेत आसन्। षट्त्रिंशः ओम इमाम एषाम पृथिवीम वस्त एकोऽन्तरिक्षम पर्येको बभूव दिवमेषाम ददते यो विधर्ता विश्वा आशा प्रतिरक्षन्त्येके। सप्तत्रिंशः सैंतीसवां ओम यो विद्यात् सूत्रम विततम यस्मिन्नोताः प्रजा इमाः सूत्रम सूत्रस्य यो विद्यात् स विद्यात् ब्राह्मणम् महत्।
अष्टात्रिंशत् ओम वेदाहम सूत्रम विततम यस्मिन्नोतः प्रजा इमा सूत्रम सूत्रस्याहम वेदाथो यद् ब्राह्मणम् महत् एकोनचत्वारिंशः उनचालीसवां ओम यदंतराद्या वा पृथिवी अग्निरयित् प्रदहन विश्वदाव्यः यत्रा तिष्ठन्नेक पत्नी परस्तात् क्वेवासीन् मातरिश्वा तदानीम् चत्वारिंशः चालीसवां ओम अप्स्वासीन मातरिश्वा प्रविष्टः प्रविष्टा देवा सलिलान्यासन् बृहन् हतस्थौ रजसो विमानः पवमानो हरित आविवेश एक चत्वारिंशः इकतालीसवां ओम उत्तरेणेव गायत्री ममृतेधि विचक्रमे सामना ये साम संविदु रजस्तद्दृशेक्व ओम निवेशन संगमनो वसूनाम देव इव सविता सत्य धर्मा इंद्रो न तस्थौ समरे धनानाम त्रिचत्वारिंशः तयालीस्मा ओम पुंडरीकम नवद्वारम त्रिभिर्गुणेभिरावृतम तस्मिन् यद् यक्षमात्मन्वत् तद्वै ब्रह्म विदो विदुः चतुश्चत्वारिंशः चम्मालीस्मा ओम अकामो धीरो अमृत स्वयंभू रसेन तृप्तो न कुतश्चनो न तमेव विद्वान्न विभाय मृत्यो रात्मानं धीर मजरं युवानम् अथ अथर्वेद संहितायां दशमे कांडे नवमं सूक्तं प्रथमः ओम अघायतामपि नह्या मुखानि सपत्नेषु वज्रमर्पयितम् इंद्रेण दत्ता प्रथमा शतौ दना भ्रातृव्यघ्नि यजमानस्य गातुः द्वितीयः ओम वेदिष्टे चर्म भवतु बर्हिर्लोमानि यानि ते एषा त्वा रशनाग्रभीत् ग्रावा त्वयि शोधिनित्यतु तृतीयः ओम बालास्ते प्रोक्षणी सन्तु जिह्वासं माष्ट्वघ्ने शुद्धा त्वं यज्ञा भूत्वा दिवं प्रेहि शतौदने चतुर्थः ओम यः शतौदनां पचति कामप्रेण सकल्पते प्रीता यस्यर्त्विजः सर्वे यन्ति यथायथम् ओम स स्वर्गमारोहति यत्रादस्त्रिदिवं दिवः अपूपनाभिं कृत्वा यो ददाति शतौदनां षष्ठः ओम सतान लोकान समाप्नोति ये दिव्या ये च पार्थिवाः हिरण्य ज्योतिषं कृत्वा यो ददाति शतौदनां सप्तमः ओम ये ते देवी शमितारः पक्तारो ये च ते जनाः ते त्वा सर्वे गोप्स्यन्ति मैभ्यो भैषी शतौदने अष्टमः ओम वसवस्त्वा दक्षिणतः उत्तरान् मरुतस्त्वा आदित्याः पश्चात् गोप्स्यन्ति साग्निष्टो ममतिद्रव नवमः ओम देवाः पितरो मनुष्या गन्धर्वाप्सरसश्च ये ते त्वा सर्वे गोप्स्यन्ति सातिरात्र मतिद्रव दशमः ओम अन्तरिक्षं दिवं भूमि मादित्यान् मरुतो दिशः लोकान् स सर्वानाप्नोति यो ददाति शतौदनाम् एकादशः ओम घृतं प्रोक्षन्ति सुभगा देवी देवान् गमिष्यति पक्तारम् अग्न्येमा हिंसीर् दिवं प्रेहि शतौदने द्वादशः ओम ये देवादिविशदो अन्तरिक्ष सदश्च ये चेमे भूम्यामधि तेभ्यस्त्वं धुक्ष्व सर्वदा क्षीरं सर्पिरथो मधु त्रयोदशः तेरहवां ओम यत्ते शिरो यत्ते मुखं यौ कर्णौ ये च ते हनु आमिक्षां दुर्रतां दात्रे क्षीरं सर्पिरथो मधु चतुर्दशः ओम यौता औ ओष्ठौ ये नासिके ये श्रृंगे ये च ते क्षिणी आमिक्षां दुर्रतां दात्रे क्षीरं सर्पिरथो मधु पञ्चदशः पन्द्रहवां
ओम यत्ते क्लोमा यद्धृदयम् पुरी तत्सह कंठिका आमिक्षाम दुर्हृताम दात्रे क्षीरम सर्पी रथो मधु। षोडश सोलहवा ओम यत्ते यकृद ये मतस्ने यदांत्रम याश्चते गुदाह आमिक्षाम दुर्हृताम दात्रे क्षीरम सर्पी रथो मधु। सप्तदश सत्रवा ओम यस्ते प्लाशिर्यो वनिष्ठुर यौ कुक्षी यच्च चर्मते आमिक्षाम दुर्हृताम दात्रे क्षीरम सर्पी रथो मधु। अष्टादश अठारवा ओम यत्ते मज्जा यदस्थि यन्मांसम यच्च लोहितम् आमिक्षाम दुर्हृताम दात्रे क्षीरम सर्पी रथो मधु। एकोनविंशः उन्नीसवा ओम यौते बाहू ये दोषणी या वंसौ याचते ककुत् आमिक्षाम दुर्हृताम दात्रे क्षीरम सर्पी रथो मधु। विंशः बीसवा ओम यास्ते ग्रीवा ये स्कंधा या पृष्टिर्याश्च पर्षवः आमिक्षाम दुर्हृताम दात्रे क्षीरम सर्पी रथो मधु। एकविंशः ओम यौत ऊरु अष्ठीवन्तौ ये श्रोणी याचते भसत् आमिक्षाम दुर्हृताम दात्रे क्षीरम सर्पी रथो मधु। द्वाविंशः बाईसवा ओम यत्ते पुच्छम येते बाला यदूधो ये च ते स्तनाः आमिक्षाम दुर्हृताम दात्रे क्षीरम सर्पी रथो मधु। त्रयोविंशः तेईसवा ओम यास्ते जंघा या कुष्ठिका रिच्छरा ये च ते शफाः आमिक्षाम दुर्हृताम दात्रे क्षीरम सर्पी रथो मधु। चतुर्विंशः चौबीसवा ओम यत्ते चर्म शतौदने यानि लोमान्यग्न्ये आमिक्षाम दुर्हृताम दात्रे क्षीरम सर्पी रथो मधु। पंचविंशः ओम क्रोडौतेस्ताम पुरोडाशा वाज्येनाभिघारितौ तौ पक्षौ देवी कृत्वा सापक्तारं दिवं वह। षड्विंशः छब्बीसवा ओम उल्लूखले मुसले यश्च चर्मणि यो वा शूर्पे तण्डुलः कणः यं वा वातो मातरिष्वा पवमानो ममाथाग्निष्टद्धूता सुहुतं कृणोतु। सप्तविंशः सत्ताईसवा ओम अपो देवीर मधुमतीर घृतश्चुतो ब्रह्मणाम हस्तेषु प्रपृथक् साधयामि यत् कामा इदमभिषेचामि वोहम् तन्मे सर्वं संपद्यताम् वयम् स्यामा पतयोरयीणाम्। अथ श्रीमद् अथर्ववेद संहितायाम् दशमे काण्डे दशमं सूक्तम् प्रथमः ओम नमस्ते जायमानायै जाताय उतुते नमः बालेभ्य शफेभ्यो रूपायाग्नेते नमः। द्वितीयः ओम यो विद्यात् सप्त प्रवतः सप्त विद्यात् परावतः शिरो यज्ञस्य यो विद्यात् सवशां प्रति गृह्णीयात्। तृतीयः ओम वेदाहं सप्त प्रवतः सप्त वेद परावतः शिरो यज्ञस्याहं वेद सोमं चास्यां विचक्षणम्। चतुर्थः ओम यया द्यौर्यया पृथिवी ययापो गुपिता इमाः वशां सहस्रधारां ब्रह्मणाच्छा वदामसि। पञ्चमः ओम शतं कंसाः शतं दोग्धारः शतं गोप्तारो अधिपृष्ठे अस्याः ये देवास्तस्यां प्राणन्ति ते वशां विदुरेकधा। षष्ठः ओम यज्ञपदी राक्षीरा स्वधा प्राणा महीलुका वशा पर्जन्य पत्नी देवा अप्येति ब्रह्मणा। सप्तमः ओम अनुत्वाग्निः प्राविश दनुसोमो वशेत्वा ऊधस्ते भद्रे पर्जन्यो विद्युतस्ते स्तना वशे। अष्टमः ओम अपस्त्वं धुक्षे प्रथमा उर्वरा अपरावशे
तृतीयम् राष्ट्रम् धुक्षेन्नम् क्षीरम् वशेत्वम्। नवमः ओम् यदादित्यैर्हूयमानोपातिष्ठरितावरी इन्द्रः सहस्रम् पात्रान् सोमम् त्वापाय यद्वशे। दशमः ओम् यदनूचीन्द्रमयिरात्वा ऋषभोह्वयत् तस्मात्ते वृत्रहापयः क्षीरम् क्रुद्धो हरद्वशे। एकादशः ग्यारहमः ओम् यत्ते क्रुद्धो धनपति राक्षीरमहरद्वशे इदम् तदद्य नाकस्त्रिषु पात्रेषु रक्षति। द्वादशः बारहवः ओम् त्रिषु पात्रेषु तम् सोम मा देव्यहरद्वशा अथर्वा यत्र दीक्षितो बर्हिष्यास्त हिरण्यये। त्रयोदशः तेरहवः ओम् सं हि सोमेनागत समु सर्वेण पद्वता वशा समुद्र मध्यष्ठाद् गन्धर्वैः कलिभिः सह। चतुर्दशः चौदहवः ओम् सं हि वातेनागत समु सर्वैः पतत्रिभिः वशा समुद्रे प्राण्डित्यद् ऋचः सामानि बिभ्रति। पञ्चदशः ओम् सं हि सूर्येणागत समु सर्वेण चक्षुषा वशा समुद्रमत्यख्यद् भद्रा ज्योतींषि बिभ्रति। षोडशः ओम् अभिवृता हिरण्येन यदतिष्ठ रितावरी अश्वः समुद्रो भूत्वाध्यस्कन्दद्वशेत्वा। सप्तदशः सत्रवा ओम् तद्भद्रा समगच्छन्त वशाद्देष्ट्यथो स्वधा अथर्वा यत्र दीक्षितो बर्हिष्यास्त हिरण्यये। अष्टादशः अठारवा ओम् वशा माता राजन्यस्य वशा माता स्वधेतव वशाया यज्ञ आयुधम् ततश्चित्तमजायत। एकोनविंशः उन्नीसवा ओम् ऊर्ध्वो बिन्दुरुदचरद् ब्रह्मण ककुदादधि ततस्त्वम् जज्जिषे वशे ततो होता जायत। विंशः ओम् आस्नस्ते गाथा अभवन्नुष्णीहाभ्यो बलम् वशे पाजस्याज्जज्ञे यज्ञ स्तनेभ्यो रश्मयस्तव। एकविंशः इक्कीस्वा ओम् ईर्माभ्यामयनम् जातम् सख्तिभ्याम् च वशे तव आन्त्रेभ्यो जज्जिरे अत्रा उदरादधिवीरुधः। द्वाविंशः बाईस्वा ओम् यदुदरम् वरुणस्यानुप्राविशथा वशे ततस्त्वा ब्रह्मोदह्वयत् स हि नेत्रमवेत्तव। त्रयोविंशः ओम् सर्वे गर्भादवेपन्त जायमानादसुस्वः ससुवही तामाहुर् वशेति ब्रह्मभिक्लिप्तः स यस्या बन्धुः। चतुर्विंशः चौबीसवा ओम् युध एकः संसृजति यो अस्या एक इद्वशी तरांसि यज्ञा अभवन् तरसाम् चक्षुरभवद्वशा। पञ्चविंशः ओम् वशा यज्ञम् प्रत्यगृह्णाद् वशा सूर्यमधारयत् वशायामन्तरविश दोदनो ब्रह्मणा सह। षड्विंशः छब्बीसवा ओम् वशामेवामृतमाहुर्वशा मृत्युमुपासते वशेदम् सर्वमभवद् देवा मनुष्या असुराः पितर ऋषयः। सप्तविंशः सत्ताईसवा ओम् य एवम् विद्यात् स वशाम् प्रतिगृह्णीयात् तथा हि यज्ञः सर्वपाद् दुहे दात्रे नपस्फुरन्। अष्टाविंश अट्ठाईसवा ओम् तिस्रो जिह्वा वरुणस्यान्तर्दिद्यत्यासने तासाम् या मध्ये राजति सा वशा दुष्प्रतिग्रहा। एकोनत्रिंशः उन्तीस्वा ओम् चतुर्धा रेतो अभवद्वशायाः आपस्तुरीयम् अमृतम् तुरीयम् यज्ञस्तुरीयम् पशवस्तुरीयम्। त्रिंशः तीस्वा ओम् वशाद्यौर्वशा पृथिवी वशा विष्णुः प्रजापति वशाया दुग्धमपि पन्साध्या वसवश्च ये। एकत्रिंशः इकतीस्वा ओम् वशाया दुग्धम् पीत्वा साध्या वसवश्च ये
ते वै प्रत्नस्य विष्टपि पयो अस्या उपासते। द्वात्रिंशः बत्तीस्मा ओम सोममे नामेके दुर्जे ऋतमेक उपासते य एवं विदुषे वशाम तदुस्ते गतास्त्रिदिवं दिवः। त्रयस्त्रिंशः तैतीस्वा ओम ब्राह्मणेभ्यो वशाम दत्वा सर्वान् लोकान् समश्नुते ऋतम ह्यस्यामार्पित मति ब्रह्माथो तपः। चतुस्त्रिंशः चौंतीस्वा ओम वशाम देवा उपजीवन्ति वशाम मनुष्या उत वशेदम सर्वमभवद् यावत् सूर्यो विपश्यति। इति श्रीमद् अथर्वेद संहितायाम् दशमं कांडं समाप्तिमगमत्।